सिद्धान्तबिन्दु कार्यशालायां समेषाम् अत्र स्वागतम्। यथा पूर्वम् आचार्याः पाठयितुम् आगताः वर्तन्ते। अत्र सिद्धान्तबिन्दु ग्रन्थे केचन आचार्याः विषयविभागं कृत्वा स्वस्व विषयस्य प्रतिपादनम् अत्र कुर्वन्तः आगताः सन्ति। एवं अस्मिन् दिने पुनः अपि च अग्रिमे दिने परश्वः च एवं दिनत्रयं यावत् पाठयितुम् अत्र समागताः सन्ति सचिनाचार्याः। एते वेदविज्ञानगुरुकुले अधीत्य अधुना रामटेक् कविकुलगुरु विश्वविद्यालये असिस्टेंट प्रोफेसर रूपेण कार्यं कुर्वाणाः वर्तन्ते। इतः परम् एते कक्षां स्वीकुर्वन्ति। श्रूयते वा? श्रूयते आचार्य। आचार्य। अस्तु। श्री गुरुभ्यो नमः। श्री शंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं गुरुं प्रणम्य वेदांत शास्त्र श्रवणालसानां बोधाय कुर्वे कमपि प्रयत्नम्। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशर्षिभ्यो महाभ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि। श्री गुरुभ्यो नमः। एतावत् पर्यन्तं प्रायः तृतीय श्लोक पर्यन्तं पाठः अग्रे नीतः अस्ति। तत्र च चतुर्थ श्लोक पर्यन्तं तत्र चतुर्थ श्लोके तावत् न सांख्यं न शैवं न तत्पंचरात्रम् इत्यादि कारिकया सांख्यादि दर्शनानि भेद प्रतिपादकानि वर्तन्ते। तार्किकत्वात् तैः दर्शनैः प्रतिपाद्यं तत्त्वं न यथार्थ आत्मनः प्रकाशनं कर्तुं शक्नोति इति कृत्वा येन दर्शनेन विशिष्टस्य ब्रह्मणः अभिन्नस्य परमात्मनः अवगमः भवति तदुपादेयम् इति उक्तम्। तस्मिन्नेव क्रमे च तत्त्वमस्यादि वाक्यान्यपि विचारितानि। एतैर्वाक्यैः या अखण्डात्मिका अन्तःकरणवृत्तिर्जायते तया एव मोक्षादि सिद्धिः तथा एव परमपुरुषार्थः स एव परमपुरुषार्थः इति एतावता प्रतिपादितम्। इतः परं यत् प्राक् आत्मतत्त्वं वेदान्तशास्त्रेण अवगम्यते तस्यैव पुनः तस्य किं स्वरूपं सर्वव्यापकत्वम् अथवा अणुत्वं वा इत्यादि विषये काश्चन श्रुतयः पठ्यन्ते। तादृश श्रुतिपाठात् भवति सन्देहः। यथा तत्र अवतारग्रन्थे उच्यते स य एषोणिमा अणोरणीयानिति इत्यादि। अर्थात् एतावता यः आत्मा अभेदेन अवगन्तव्यः वर्तते तस्य स्वरूपं किं सः अणुत्वेन यथा श्रूयते तथा अणुत्वपरिमाणकः वर्तते अथवा तस्य आत्मनः व्यापकत्वमस्ति इति रूपेण भवति सन्देहः। तदर्थम् अग्रिमा या कारिका वर्तते पंचमी कारिका या वर्तते तया च अयं सन्देहः निराक्रियते। तत्र च आयाति ननु स य एषोणिमा अणोरणीयान् इति ब्रह्मणः अणुत्वश्रुतेः अंगुष्ठमात्रः पुरुषः आराग्रमात्रो ह्यवरो विदृष्टः इत्यादि श्रुति प्रतिपादित अणुत्व विशिष्ट जीवाभिन्नत्वाच्च न ब्रह्मणः सर्वव्यापकत्वम् इत्याशंक्य इति एवं। तत्र आशंका कर्तुः अभिप्रायः कः इति चेत् अस्माभिः द्रष्टव्यं। तत्र छान्दोग्ये एव पठ्यते स य एषोणिमा इति काचित् श्रुतिः। अनया श्रुत्या आत्मनः अणुत्वम् इत्यस्य अणुत्वं प्रतिपाद्यते।
तथा च अणोः अणीयान् इति अनया श्रुत्या च अणुअपेक्षयापि आत्मनः सूक्ष्मतरत्वं वर्तते इति सूक्ष्मतमत्वं वर्तते इति प्रतिपाद्यते। तर्हि उभाभ्यामपि वाक्याभ्यां ब्रह्मणः अणुत्वमायातं। तथैव च कठोपनिषदि अंगुष्ठमात्रः पुरुषः इत्यादि श्रुत्या किंच आराग्रमात्रो ह्यवरोऽपि दृष्टः इत्यादि श्वेताश्वतरोपनिषदः श्रुत्या च अंगुष्ठमात्रत्व श्रुतिः अपि परमा किम् आत्मनः जीवस्य सूक्ष्मत्वं प्रतिपादयति। तादृश ब्रह्मणः जीवेन अभिन्नत्वात् यदि जीवस्य सूक्ष्मत्वं वर्तते तर्हि ब्रह्मणः अपि सूक्ष्मत्वं स्यात्। यतोहि जीवब्रह्मणोः अभेदः एव वेदान्ते अङ्गीक्रियते। जीवस्यापि अणुत्वेन श्रूयमाणत्वात् ब्रह्मणः अपि प्राक्तनश्रुतिषु अणुत्वेनैव प्रत्यभिज्ञायमानत्वात् यत् वेदान्ते ब्रह्मणः सर्वव्यापकत्वम् अंगीकृतं तत् कथं तद् भवितुं नार्हति इति आक्षेप्तुः आशयः। तदेव तन्निराकर्तुं न चोर्ध्वं न चाधः इत्यादि कारिका तत्र पठ्यते। अतः कथमिदं यदि ब्रह्मणः सर्वव्यापकत्वं वक्तव्यं तर्हि याः श्रुतयः तत्र पठिताः वर्तन्ते तासां श्रुतीनां का कथा केन रूपेण व्याख्यानं करणीयम् इत्यस्माभिरवगन्तव्यं। तथा च जीवस्यापि सूक्ष्मत्वं प्रतिपादयितुम् उपन्यस्ताः याः श्रुतयः वर्तन्ते तासां श्रुतीनां का कथा इति वक्तव्यं। यदि उभयोः एकस्याः अपि श्रुतेः प्रामाण्यं शब्दतः स्वीक्रियते चेत् अवश्यं तत्र ब्रह्मणः सर्वव्यापकत्वं त्यक्तव्यं भवति। एकं तु ब्रह्म जीवात् भिन्नं वर्तते इति वक्तव्यम्, अन्यथा यदि जीवात् अभिन्नमेव ब्रह्म वर्तते तर्हि सूक्ष्मत्वप्रतिपादकश्रुतीनां तात्पर्यं कुत्र अस्ति इति वक्तव्यम्। तथा च ब्रह्मैवेदमृतं पुरस्तात् ब्रह्म पश्चात् ब्रह्म दक्षिणतश्चोत्तरेण अधश्चोर्ध्वं प्रसदं ब्रह्मैवेदं विश्वमिदं वरिष्ठं तदेतद् ब्रह्म अपूर्वम् अनपरम् अनन्तरम् अबाह्यम् इत्याद्याः श्रुतयः निर्विशेषमेव ब्रह्म प्रतिपादयन्ति इति पूर्वोक्तमेव दृढयन्नाह। तर्हि एतावता यदा क्षिप्तं तासां श्रुतीनां का कथा। तथा च न केवलं श्रुतौ नाम श्रुतिभिः ब्रह्मणः सूक्ष्मत्वमेव प्रतिपाद्यते, अपि तु तत्र ब्रह्मैवेदमृतं पुरस्ताद् इत्यादि यः श्रुतिः यत्र उपन्यस्ता वर्तते मण्डकोपनिषदः तस्यां श्रुतौ ब्रह्मणः सर्वव्यापकत्वं ब्रह्म पुरस्तात् पश्चात् दक्षिणतः उत्तरेण अधः ऊर्ध्वं सर्वत्र प्रसृतम् इत्यादि तत्र सर्वासु दिक्षु वर्तते इति तात्पर्यं न, अपि तु अस्याः श्रुतेः ब्रह्मणः सर्वव्यापकत्वप्रतिपादने तात्पर्यं। तर्हि एका काचित् श्रुतिः ब्रह्मणः सूक्ष्मत्वं प्रतिपादयति, अणुत्वं प्रतिपादयति, अपरा च महत्त्वं सर्वव्यापकत्वं प्रतिपादयति कथं। तर्हि इत्थं तत्र अस्माभिः निर्णयः कर्तव्यः। तत्र ब्रह्म अपूर्वम् अनपरम् अनन्तरम् अवाह्यम् इत्यादि बृहदारण्यकश्रुत्यापि तदेव सिद्धं भवति यत् ब्रह्मणः सर्वव्यापकत्वम् इति। तर्हि सूक्ष्मत्वप्रतिपादकश्रुतीनां कः अभिप्रायः इति चेत् यथा तत् उदाहरणम् अस्यां कारिकायां उच्यते। कारिका च न चोर्ध्वं न चाधः न च अन्तः न बाह्यं न मध्यं न तिर्यं न पूर्वा अपरादिक् वियद्व्यापकत्वात् अखण्डैकरूपः तत् एकः तदेको वशिष्ठः शिवः केवलः अहम् इति। अत्र पश्यन्तु, वियद्व्यापकत्वात् इति हेतुः अत्र प्रदत्तः अस्ति। तत्र वियद्व्यापकत्वादिति हेतोः कः अभिप्रायः इति अस्माभिः दृश्यते चेत् इदानीं यथा आकाशः सर्वगतः तस्य सर्वव्यापकत्वं यथा वर्तते तद्वदेव ब्रह्मणः अपि सर्वव्यापकत्वं वर्तते इति सामान्यतः अर्थः प्रतिपाद्यते। तर्हि आकाशस्य तु सर्वव्यापकत्वं सर्वगतत्वं च सिद्धं, ब्रह्मणः अपि स्वीक्रियते चेदपि क्लेशो नास्ति। किन्तु यदि ब्रह्मणः सर्वगतत्वं स्वीक्रियते आकाशवत् तर्हि तस्य सूक्ष्मत्वं कथं।
इति चेत् तदर्थं समाधानं दीयते यथा अत्यन्तं महती पृथिवी महाश्च आकाशः तर्हि पृथिव्याकाशयोर्मध्ये किं सूक्ष्मम् इति यदा जिज्ञास्यते तदानीं सर्वगतस्यापि आकाशस्य सूक्ष्मत्वं यथा उच्यते तद्वदेव ब्रह्मणः अपि सर्वगतत्वेपि अन्यापेक्षया तत्र सूक्ष्मत्वं सर्वगत नाम ब्रह्मणा यद्यपि सर्वगतत्वमस्ति तथापि अन्यापेक्षया सूक्ष्मत्वं वर्तते इति सूक्ष्मत्वप्रतिपादकश्रुतीनां तत्र तात्पर्यम् अस्माभिः वक्तव्यम्। तदेव च अत्र वदति तर्हि सर्वव्यापकत्वबोधिकाः याः श्रुतयः वर्तन्ते तासां श्रुतीनां स्वार्थे तात्पर्यं वर्तते किन्तु याभिः श्रुतिभिः अणोरणीयान् अथवा य एषोणिमा इत्याद्यायाः श्रुतयः वर्तन्ते तासां श्रुतीनां ब्रह्मणः अणुत्वप्रतिपादने तात्पर्यं न अपि तु ब्रह्मणः सूक्ष्मत्वबोधने तात्पर्यं वर्तते इति अस्माभिः तत्र निर्णयः कर्तव्यः। अतः इदं यच्च यावत् अस्माभिः श्रुतीनाम् अवलोकनेन अवगतं तदेव अत्र कारिकया उपस्थापयति भगवान्। न चोर्ध्वं न चाधः अर्थात् तत्र ऊर्ध्वम् अधः न अन्तः न बाह्यम् इत्यादि यः निषेधः वर्तते सः निषेधः ब्रह्मणः सर्वगतत्वप्रतिपादने न तस्य निषेधस्यापि तात्पर्यं निषेध्ये वस्तुनि न अपि तु ब्रह्मणः सर्वगतत्वप्रतिपादने एव तेषां सर्वेषामपि शब्दानां तात्पर्यम्। अन्यथा कदाचित् आशंका स्यात् यदि ब्रह्म ऊर्ध्वं न च अधः न अन्तः न बहिः न बाह्यं न मध्यं न तिर्यङ् इत्यादिकं यदि निषिध्यते तर्हि अयं निषेधः नाम प्राप्तिपूर्वको हि निषेधः इति कश्चन न्यायः। कश्चित् पदार्थः यदि निषिध्यते तर्हि तत्र आदौ सः निषेधः प्राप्तो वा ब्रह्मणः यदि ब्रह्म ऊर्ध्वं न इति यदि उच्यते तर्हि ब्रह्मणः ऊर्ध्वता प्राप्ता वा बाह्यता प्राप्ता वा इति अस्माभिः अवगन्तव्यम् इति तत्र आशंका भवेत्। यदि शब्दशः तात्पर्यम् अवगन्तव्यं तर्हि इदानीम् अन्यथापि उच्यते तत्र यदि कस्यचित् अभावः वक्तव्यः तर्हि तत्र प्रतियोगी सत्त्वेन तत्र तस्य उपस्थानम् अपेक्षते। तर्हि प्रतियोगिनः कारणत्वं यदि अत्र निषेधः यथार्थेन अस्माभिः स्वीक्रियते तर्हि निषेध्यस्य वस्तुनः तत्र सत्त्वं स्यात् किन्तु तथा अस्ति वा यदि ब्रह्मणा ऊर्ध्वादिनिषेधः क्रियते तर्हि ब्रह्म ऊर्ध्वमस्ति इति कुतश्चित् प्राप्तं वा ब्रह्म अधः अस्ति इति कुतश्चित् प्राप्तं वा तस्य अन्तवत्वं प्राप्तं वा इति चेत् यदि प्राप्तं तदानीमेव निषेधः तर्हि अत्र निषेधस्य किं तात्पर्यम् इति चेत् अत्र निषेधस्य निषेध्ये तात्पर्यं न अपि तु ब्रह्मणा सर्वगतत्वबोधने एव तात्पर्यं वर्तते इति अस्माभिः अवगन्तव्यम्। तर्हि यदि प्राप्तिरेव नास्ति तर्हि निषेधः कथम् इति चेत् प्राप्तिः अपि केन रूपेण यथा तत्र अस्माभिः लौकिकदृष्टान्तेन अवगन्तव्यं यथा रज्जौ अविद्यमानस्य सर्पस्य नायं सर्पः इति एवं रूपेण अविद्यमानस्यैव सर्पस्य अप्राप्तस्यैव सर्पस्य किं क्रियते निषेधः यथा क्रियते तद्वदेव अज्ञानादिना ऊर्ध्वादिरूपेण यः व्यवहारः ब्रह्मणि प्राप्तः तस्यैव अज्ञानेन प्राप्तस्यैव सकलस्यापि व्यवहारस्य निषेधः वर्तते अन्यथा निषेधव्याख्यानं तत्र अस्माभिः कर्तुं न शक्यते। तस्मात् व्यद्व्यापकत्वात् अखण्डैकरूपः तदेकः इति एवं रूपेण तत्र योजना करणीया। तर्हि व्यद्व्यापकत्वादित्यस्य द्विधा तत्र अर्थः वर्ण्यते। वियद्व्यापकत्वात् आकाशवत् सर्वगतश्च नित्यः इति श्रुतेः तत्र ब्रह्मणः सर्वगतत्वप्रतिपादने तत् हेतुद्वयम् एकः हेतुः वर्तते वियद्व्यापकत्वादिति द्वितीयश्च आकाशवत् सर्वगतश्च नित्यः इति। तत्र यथा आकाशः सर्वगतः नित्यश्च वर्तते तद्वदेव ब्रह्मापि आत्मापि आकाशवत् सर्वगतः नित्यश्च वर्तते इति
तात्पर्यं तस्य तत्र किं प्रमाणम् इति चेत् आकाशवत् सर्वगतश्च नित्यः इति तत्र श्रुतिरेव प्रमाणम् एवं रूपेण वियद्व्यापकत्वादित्यस्य अर्थः तत्र द्वितीयः अर्थः अस्ति वियतः व्यापकत्वादिति वा तत्र प्रथमा नाम द्विधा व्याख्यानकरणे तत्र हेतुः कः इत्यपि अस्माभिः तत्र द्रष्टव्यम् नाम आकाशोपि अस्माकं वेदान्तसिद्धान्ते तस्य आपेक्षिकनित्यत्वमेव अङ्गीक्रियते अर्थात् यावत्पर्यन्तं भूतादीनां स्थितिः तावत्पर्यन्तम् आकाशः तिष्ठति अतः तस्य आपेक्षिकनित्यत्वं वर्तते न तु यथार्थनित्यत्वं वर्तते यदा तु प्रलयो भवति तदानीं तस्य स्वकारणे तत्र आत्मनः सकाशात् आकाशः उत्पन्नः इति श्रुतिः तत्र आत्मनि स्वकारणे लयो भवति तस्मात् आकाशस्यापि लयत्वात् सर्वदा तद्व्यापकत्वं वक्तुं न शक्यते प्रलयकालादिषु आकाशस्यापि नाशदर्शनात् अतः आकाशः तत्र नित्यः कथम् इति चेत् बद्धानां जीवानाम् अपेक्षया आकाशस्य नित्यत्वं वर्तते इति कृत्वा तेन नाम तत्र संसारापेक्षया यथा आकाशस्य नित्यत्वं प्रसिद्धं तद्वदेव आकाशवत् सर्वगतत्वम् इत्यादिकं योजनीयं तर्हि अस्मिन् पक्षे दोषः वर्तते इति कृत्वा वियद्व्यापकत्वादित्यत्र द्वितीयं व्याख्यानं क्रियते किं वियतः व्यापकत्वादिति वा वियतः व्यापकत्वादित्यस्य को अभिप्रायः वियतः अर्थात् आकाशापेक्षयापि परमात्मनः ब्रह्मणः आत्मनः व्यापकत्वम् अस्ति अर्थात् आकाशस्य तु प्रलयादिषु नाशो दृष्टः यद्यपि तत्र लौकिकबुद्ध्यपेक्षया आकाशस्य नित्यत्वं सर्वगतत्वं व्यापकत्वं च उपलभ्यते सम्यक् किन्तु तथापि महाप्रलयादिषु आकाशस्यापि स्वकारणे नाशो दृष्टः अतः तदपेक्षया आकाशापेक्षयापि अस्य परमात्मनः व्यापकत्वं वर्तते तथा च आकाशापेक्षयापि परमात्मनः व्यापकत्वमस्ति सर्वगतत्वमस्ति इत्यत्र किं प्रमाणम् इति चेत् ज्यायान् आकाशात् महतो महीयान् इत्यादि श्रुतेः ज्यायान् आकाशादिति श्रुतिः अर्थात् आकाशापेक्षयापि अयमात्मा ज्यायान् वर्तते तर्हि एतावता च आकाश वियद्व्यापकत्वादित्यनेन हेतुना परमात्मनः नाम व्यापकत्वं सर्वगतत्वं च सिद्धं किन्तु जीवेन सह अभेदः जीव नाम जीवप्रतिपादिकानां श्रुतीनाम् इदानीं एताभिः श्रुतिभिः सह सम्बन्धः वक्तव्यः यतो हि जीवब्रह्मणो अभेदः उच्यते जीवप्रतिपादिका श्रुतयस्तु जीवं सूक्ष्मत्वेन अणुत्वेन वा अंगुष्ठमात्रत्वेन वा प्रतिपादयन्ति परमात्मनस्तु ज्यायानाकाशाद्वा आकाशवत् सर्वगतश्च नित्यः इत्यादि श्रुतेः व्यापकत्वं प्रतिपाद्यते आत्मनः तर्हि कथं जीवात्मनोस्तत्र अभेदः तत्प्रति कथम् इति चेत् जीवस्यापि सकलदेहव्यापि चैतन्योपलब्ध्या महत्वेपि उपाधिधर्माध्यासेन आराग्रमात्रत्वात् अभिधानात् बुद्धेः गुणेनात्मगुणेन चैव शाराग्रमात्रो शवरोऽपि दृष्टः इति श्रुतेः ब्रह्मणश्च सूक्ष्मत्वाभिप्रायेण अणुत्वव्यपदेशात् शेषम् अतिरोहितार्थम् इति कोऽभिप्रायः तर्हि आराग्रमात्रो ह्यवरोऽपि दृष्टः इत्यादि श्रुतीनां तत्र अणुत्व नाम अणुत्वविशिष्टजीवप्रतिपादकश्रुतीनां कथम् इदानीं तत्र समन्वयः करणीयः यदि अणुत्वमेव एतेषां जीवानां सिद्धं तर्हि ब्रह्मणः सर्वव्यापकत्वं कथं तत्र वक्तव्यम् अभेदे सति कथं ब्रह्मणः सर्वव्यापकत्वम् एतेषां च कथं तत्र योजना करणीया इति चेत् तत्र उच्यते इदानीं महतो महीयान् इत्यादि श्रुत्या च अस्माकं देहस्य यदि अणुत्वं स्यात् नाम इदानीं देहस्य क्षम्यतां जीवस्य यदि अणुत्वं स्यात् तर्हि शरीरस्य कस्मिंश्चित् एकस्मिन् भागे जीवोपलब्धिः भवेत् यदि जीवोपलब्धिर्भवेत् तर्हि शैत्यकाले कदाचित् गङ्गायां
यदा स्नानादिकं क्रियते तदानीं यः शैत्यानुभवः जीवेन प्राप्यते तत्र केवलं तद्देशस्पर्शमात्रेण केवलं तस्मिन् देशे एव शैत्यानुभवः स्यात्। किन्तु यदा स्नानादिकं क्रियते तदानीं तु सकलशरीरेपि शैत्योपलब्धिर्भवति। यदि जीवस्य अणुपरिमाणत्वं स्यात् तर्हि समग्रशरीरे अङ्गुष्ठपरिमाणत्वं वा अणुपरिमाणत्वं वा यदि स्यात् तर्हि समग्रशरीरे शैत्योपलब्धिर्न स्यात्। तर्हि किं जीवः महान् वा महत्तत्त्वं वा इति चेत् जीवस्य यदि एतदुपरि पृच्छ्यते भवतु यदि जीवः महान् इति यदि भवद्भिरङ्गीक्रियते तदानीं शरीरात् व्यतिरिक्तमपि जीवोपलब्धिः स्यात्। तर्हि अयं पक्षः इष्टो वा इति चेत् इष्टः एव। कुतः इति चेत् कदाचित् योगिनां तत्र अस्माभिः दृष्टं योगिनः योगबलात् देशात् देशान्तरमपि गन्तुं वस्तुनः गन्तुं शक्नुवन्ति, वस्तुनः प्रत्यक्षज्ञानं प्राप्नुवन्ति। तत् कथं सिद्ध्यति इति चेत् यतः जीवः तत्र विभुः वर्तते इति कृत्वा तस्य महत्वादेव तत् प्राप्तिर्भवति। तर्हि एवं रूपेण यदि जीवः विभुः अयमपि सर्वगतः व्यापकः सर्वत्रापि व्याप्तः वर्तते तर्हि घटपटादिष्वपि जीवोपलब्धिः स्यात्। तथा संभवति वा इति चेत् घटपटादिष्वपि जीवः अस्ति। तर्हि यथा यदि घटपटादिषु जीवः अस्ति तर्हि यथा अस्मासु उपलभ्यते तथा घटपटादिष्वपि तत्र उपलभ्येत। कुतः न उपलभ्यते इति चेत् अस्माकं नाम अस्माकं यत् शरीरं तेषां शरीराणां तत् जीवस्य अभिव्यक्ति सामर्थ्यं नाम अभिव्यक्ति कर्तुं सामर्थ्यम् अस्माकं शरीरेषु वर्तते। घटपटादिषु तथा अभिव्यक्ति सामर्थ्यं नास्ति इति कृत्वा तत्रापि जीवस्य वा आत्मनः सत्त्वमस्ति चेदपि तत्र तेषां भानं न भवति। अतः तत्र अणुत्वम् अणोरपि अपेक्षया अणीयान् अङ्गुष्ठमात्रत्वम् इत्यादिकं यद्यत् प्रतिपाद्यते तत्सर्वं यतः इदं सूक्ष्मतत्त्वं सामान्येन अवगन्तुं न शक्यते इति कृत्वा सूक्ष्मत्वं तत्र ज्ञानापेक्षया तत्र नाम विज्ञातुम् इदं सूक्ष्मं वर्तते इति सूक्ष्मता प्रतिपादने तात्पर्यं न तु वस्तुतः जीवस्य किं परिमाणमिति चेत् अणुत्वादि परिमाण प्रतिपादने तासामपि श्रुतीनां तात्पर्यम्। तस्मात् सर्वव्यापकत्वं जीवस्यापि वर्तते परमात्मनः अपि वर्तते उभयोरपि अभेदोपि वर्तते इति कृत्वा योऽयम् आक्षेपः अत्र कृतः यः प्रश्नः कृतः सः अत्र भवितुं नार्हति। अग्रे तस्मात् पश्यन्तु अत्र ब्रह्मणः सूक्ष्मत्वाभिप्रायेण अणुत्वव्यपदेशात् इति तद्वदेव नाम ब्रह्मप्रतिपादिकाः याः श्रुतयः वर्तन्ते तासां श्रुतीनामपि तात्पर्यं ब्रह्मणः सूक्ष्मत्वमेव वर्तते इति प्रतिपादने तात्पर्यं सूक्ष्मत्वमित्यस्य सूक्ष्मपरिमाणत्वं वर्तते इति प्रतिपादने तात्पर्यं न अपि तु ब्रह्मणः दुर्विज्ञेयत्वं वर्तते। तत्र सूक्ष्मत्वमपि यथा सर्वव्यापकस्य नाम सर्वगतस्य आकाशस्य पृथिव्याद्यपेक्षया सूक्ष्मत्वं यथा दार्शनिकैः स्वीक्रियते तथा कुतः सूक्ष्मवेद्यत्वात् तेषां सूक्ष्मत्वं न तु वस्तुतः तत्र सूक्ष्मत्वं वर्तते। अतः तासां श्रुतीनामपि तात्पर्यम् इत्थं योजनीयम्। पुनः अग्रिमा कारिका ननु ब्रह्मणः जगदुपादानत्वेन उपादानोपादेयोश्च अभेदात् विचित्रजगदभिन्नत्वेन ब्रह्मणः दुःखरूपत्वात् न तदभिन्नत्वेन जीवस्य परमपुरुषार्थप्राप्तिः इति आक्षेपः। कोऽभिप्रायः? इदानीं वेदान्तसिद्धान्ते तावत् जगतः उपादानं किम् इति चेत् ब्रह्मैव। तर्हि
उपादान उपादेययोश्च अभेदः सत्कार्यवादः अङ्गीक्रियते। सत्कार्यवादे तावत् कार्यं कारणे एव अस्ति, कारणञ्च कार्यात्मना परिणमते विवर्तते वा, तर्हि कार्यकारणयोः अभिन्नत्वं वर्तते। प्रकृते यदि ब्रह्म जगतः कारणमस्ति तर्हि ब्रह्म जगतः अभिन्नं स्यात्। यदि ब्रह्म जगतः अभिन्नं भवेत् तर्हि उभय नाम परस्परम् उभयोरपि अभेदः एव यदि वर्तते तर्हि एतादृशं विचित्ररचनारूपं यद् जगद् वर्तते अस्य जगतः यद् वैचित्र्यं दुःखादिरूपं तदपि ब्रह्मणः अभिन्नं स्यात्। यतोहि जगतः ब्रह्मणः भेदः अस्ति चेत् जगतः यद्वा वैचित्र्यं वर्तते तत्सर्वं ब्रह्मण्यपि आगच्छेत्। जगति यदि दुःखम् अनुभूयते तर्हि तद् दुःखं ब्रह्मण्यपि स्यात्। यदि संसारगतदोषाः ब्रह्मण्यपि भवितुमर्हन्ति तर्हि जीवः परमात्मानं सम्प्राप्य अथवा परमात्मानं प्राप्य पुनः तत्र सुखी भवति, परमपुरुषार्थं प्राप्नोति इत्यादि कथम्? कुतः? परमपुरुषार्थप्राप्तये ब्रह्मज्ञानाय यः यत्नः कृतः, यद्वा तत्र ब्रह्मज्ञानं प्राप्तं तत्रापि ब्रह्मज्ञानं प्राप्य ब्रह्मणस्वरूपं प्राप्य जगदा अभिन्नतां सम्पाद्य पुनः जगद्गतदुःखमेव यदि अनुभोक्तव्यमस्ति तर्हि तादृश नाम जगतः अभिन्नब्रह्मज्ञानेन परमपुरुषार्थसिद्धिः कथम् इति आक्षेपः स्यात्। तदेतन्निराक्रियते अग्रिमया कारिकया। किम् इत्याशङ्क्य ब्रह्मणः स्वप्रकाश परमानन्दस्वरूपत्वात् निखिल जगद भ्रमाधिष्ठानत्वेन कारणत्वव्यपदेशात् अध्यस्तेन च समं सम्बन्धाभावात् न तत्र अनर्थलेशोऽपि अस्ति इत्याह न शुक्लं न कृष्णम् इत्यादि। कोऽभिप्रायः इति चेत् इदानीं सायंकाले यदि रज्जौ सर्पभ्रमः भवति तर्हि तत्र यदि तत्र रज्जुः न स्यात् तर्हि सर्पः तत्र प्रतीयेत वा इति चेत् न। तर्हि सर्पभ्रमं प्रति कारणं किं? रज्जुः वर्तते। अतः किन्तु सर्पे ये दोषाः तत्र सर्पस्य विषमयत्वम् अथवा सर्पदर्शनमात्रेण भयजनकत्वम् इत्यादि रूपेण ये सर्पगतधर्माः वर्तन्ते तेषु केऽपि धर्माः रज्जौ वर्तन्ते वा? न वर्तन्ते। तथापि यावत्पर्यन्तं रज्जौ सर्पाध्यासः भवति तावत्पर्यन्तं सर्पगतधर्माः रज्जौ आरोप्य सर्पः एव इति व्यवहारः क्रियते। तथापि सर्पगतदोषाणां गुणानां धर्माणां वा तत्र रज्जौ यथा सम्बन्धलेशो नास्ति तद्वदेव अयं यः सुखं वा दुःखं वा यद्वैचित्र्यं वर्तते तस्य सर्वस्यापि वैचित्र्यस्य विद्यमानत्वात् ब्रह्मणा तेन कोऽपि सम्बन्धः भवति, ब्रह्मणि कश्चन तत्र दोषः आयाति इति नैव आशङ्कनीयम्। एकं क्षणम्। तर्हि यथा तत्र अध्यस्तानां विषयाणां येषाम् आरोपः क्रियते तेषाम् आरोपितानाम् आरोपितस्य पदार्थस्य तद्गतधर्माणां यथा अधिष्ठाने कोऽपि सम्बन्धः न भवति तद्वदेव जगतः अध्यासः नाम जगद्गतवस्तुना धर्माणां जगद्गतसुखदुःखादीनां ब्रह्मण्यारोपः कर्तुं न शक्यते।
तत्र जगत् तावत् कल्पितमेव अस्ति। कल्पितस्य वस्तुनः किञ्चित् अधिष्ठानम् अपेक्षते, तच्च अधिष्ठानं ब्रह्मैव। यतोहि अधिष्ठानमन्तरेण अध्यासो न भवति। अधिष्ठानं तावत् किम् इति चेत् सकलस्यापि जगतः अधिष्ठानं ब्रह्मैव वर्तते। न च अधिष्ठानगतदम आरोपितस्य पदार्थस्य केचन दोषाः गुणाः वा अधिष्ठाने भवितुमर्हन्ति। तच्च शुक्तिरजतादिषु सर्प रज्ज्वादि दृष्टान्तेन अस्माभिः तत्र दृष्टम् अवगतं च। अतः परमपुरुषार्थ प्राप्ति जीवस्य परमपुरुषार्थ प्राप्तिः कथम् इति आक्षेप्तुं न शक्यते। यतोहि तद्गत दोषाः तद्गत गुणाः वा अधिष्ठाने आरोपयितुं न शक्यन्ते। ब्रह्म तु स्वप्रकाशं वर्तते, परमानन्दस्वरूपं वर्तते इति कृत्वा सकलस्यापि भ्रमरूपस्य जगतः आरोपः भवति चेदपि तेन अधिष्ठानेन कोऽपि तस्य सम्बन्धो नास्ति इति कृत्वा तद्गत अनर्थलेशः कथञ्चिदपि भवितुं नार्हति इति तमेव अर्थं दृढयति एषा कारिका। न शुक्लं न कृष्णं न रक्तं न पीतं न कुब्जं न पीनं न ह्रस्वं न दीर्घम् अरूपं तथा ज्योतिः आगारगत्वात् ज्योतिग हाँ तदेको वशिष्ठः शिवः केवलोऽहम् इति। अत्र न शुक्लं न कृष्णं न रक्तं न पीतं न कुब्जं न हीनं न ह्रस्वं न दीर्घं। तत्र शुक्ल कृष्ण रक्त पीत कुब्जादीनां योऽयं निषेधः स सर्वोऽपि आदौ सः निषेधस्तत्र कल्प्यते। कल्पयित्वा च तेषां तत्र निषेधं प्रति निषेधः क्रियते। कल्पना च कीदृशी वर्तते, अज्ञानरूपा एव। तत्र अहं कुब्जः अहं शुक्लः अहं कृष्णः इत्यत्र अहन्त्वेन आत्मानं निमित्तीकृत्य तत्र शुक्लकृष्णादिरूपः यः आरोपः वर्तते स सर्वोऽपि आरोपः कीदृशः, अज्ञानकृतः। इत्थञ्च आरोपः प्राप्तः तस्यैव आरोपस्य न शुक्लं न कृष्णम् इत्यादिना निराकरणं क्रियते। तर्हि अत्रापि शुक्ल कृष्ण रक्त पीतादीनां नाम तत्र तस्मिन् अहं पदवाच्ये परमात्मनि न वा तत्र शुक्लत्वं वर्तते न वा कृष्णत्वं रक्तं पीतं कुब्जं पीनम् इति किमपि नास्ति। तत्र ह्रस्वं दीर्घं तत्र अणुमहत् ह्रस्वं दीर्घमिति यत् चतुर्विध परिमाणं न्यायादिषु प्रसिद्धं तेषां सर्वेषामपि अत्र निषेधः क्रियते। नमस्ते आचार्य। हाँ अस्तु, ध्वन्यन्तरम् आगच्छति वा? नास्ति नास्ति। अस्तु अस्तु सम्यक्। कुब्जम् अणु पीनं महत् तेन अणुमहत् ह्रस्वं दीर्घमिति चतुर्विध परिमाण निषेधात् द्रव्यत्व प्रतिषेधः रूप्यते इति रूपं प्रमेयम्। एवम् इदानीम् अनया कारिकया परमात्मनः चिदानन्दस्वरूपत्वं प्रतिपाद्यते। तर्हि अत्रापि प्राप्तानामेव तत्र भ्रमादिना प्राप्तानामेव गुणानां वा तत्र द्रव्याणां वा निषेधः अत्र क्रियते। अत्र शुक्लं कृष्णं रक्तं पीतम् इति केवलं चत्वार्येव रूपाणि वर्तन्ते इति न ग्राह्यम्। अत्र एतानि यानि रूपाणि अत्र पठितानि वर्तन्ते ते तानि रूपाणि अन्येषामपि रूपाणाम् उपलक्षणभूतानि वर्तन्ते। तर्हि न कोऽपि तत्र अहं पदवाच्ये परमात्मनि कस्यापि रूपस्य सम्भवः भवितुं नार्हति इति तावदेव। न कुब्जं न पीनं न ह्रस्वं न दीर्घम् इत्यादिना च तत्र पीनमिति पदस्य महत् इत्यर्थः। तेन अणुमहत् ह्रस्वं दीर्घम् इति एवं रूपेण या परिमाणप्रसिद्धिर्वर्तते तस्यास्तत्र निराक्रियते, तस्याः निराकरणमत्र क्रियते। तर्हि यदि आत्मनि अणुत्वं वा ह्रस्वत्वं दीर्घत्वम् इत्यादिकं नास्ति, अणुमहत् दीर्घं ह्रस्वम् इति किं तत् परिमाणं, परिमाणश्च कः, गुणः। गुणः चेत् कुत्र भवेत्, द्रव्ये एव भवेत्।
तर्हि यदि अत्र तत्र शुक्लत्वं वा कृष्णत्वं यत्किं वा ये केऽपि यदि गुणास्तस्मिन् यदि स्वीक्रियन्ते तर्हि तावता एव आत्मनः द्रव्यत्वम् आयाति। यथा तत्र नैयायिकैः द्रव्यरूपेण आत्मनः स्वीकारः क्रियते तथा वेदान्ते आत्मनः द्रव्यत्वं नास्ति इति वेदान्तपरिभाषादिष्वपि स्थापितम्। तर्हि यत्रापि न शुक्लं कृष्णम् इत्यादि गुणानां निषेधात् तादृशगुणवत् अयम् आत्मा नास्ति गुणवच्च द्रव्यं भवति इति कृत्वा गुणानां निषेधात् तद् वान्यः आत्मा वर्तते यः वर्तेत एतावता न सिद्धं तर्हि तेन च आत्मनः द्रव्यत्वप्राप्तिः स्यात्। अतः एतादृशनिषेधात् आत्मनः द्रव्यत्वम् अपि निषिद्धम्। अरूपं तथा ज्योतिः इति उक्तम्। अरूपम् इति पदस्य रूप्यते इति रूपं प्रमेयम्। तर्हि अरूपम् इत्यस्य न प्रमेयभूतं तर्हि आत्मा प्रकृते न प्रमेयरूपः अस्ति। तर्हि कीदृशः इति चेत् सर्वेषामेव द्रव्यगुणकर्मादिपदार्थानां तत्तद्वादि अभ्युपगतानां निषेधः। एवं तत्र आत्मनः स्वरूपप्रतिपत् नाम आत्मनः किं स्वरूपम् इति विषये ये दार्शनिकाः यथा आत्मानं निरूपयन्ति तेन सर्वेषामपि निरूपणप्रकाराणाम् अनया कारिकया निषेधो भवति। यतोहि यत्र नाम गुणवत् अपि आत्मा नास्ति गुणोऽपि नास्ति तथा च अथवा कदाचित् अहं तत्र इत्यनेन यदि शुक्लादीनां सामानाधिकरण्यं योज्येत तदानीं कदाचित् आत्मनः गुणत्वप्राप्तिरपि स्यात्। अतः शुक्लस्वरूपोऽपि अहं न चेत् गुणस्वरूपः अपि आत्मा न। शुक्लवत् गुणमित्युक्ते किञ्चित् द्रव्यमाश्रित्येव तिष्ठेत् तर्हि यदि शुक्लवत् आत्मनः यदि शुक्लवत्वम् आत्मनः यदि स्वीक्रियेत तर्हि तेन द्रव्यत्वम् आयाति। तर्हि एवं रूपेण द्रव्यगुणकर्म इति केषुचिदपि तत्त्वेषु पदार्थेषु आत्मनः अन्तर्भावः अस्ति इति ये अङ्गीकुर्वन्ति तेषां सर्वेषामपि निराकरणम् अनेन अवगन्तव्यम्। तत्र किं प्रमाणम् इति चेत् तथा च श्रुतयः अस्थूलम् अनणु अह्रस्वम् अदीर्घम् अलोहितम् इत्याद्याः तथा च अशब्दमस्पर्शमरूपमव्ययं तथा रसं नित्यमगन्धवच्च इत्याद्याश्च सर्वानर्थशून्य परमात्मस्वरूपं प्रतिपादयन्ति श्रुतयः। तर्हि प्रकृते यत्र अस्थूलम् अनणु इत्यादिकं बृहदारण्यकश्रुतिः तेन आत्मनः इदानीम् अस्थूलम् अनणु अह्रस्वम् अदीर्घम् अलोहितम् इत्यनेन तत्र अस्थूलम् अनणु इत्यादि ये शब्दाः वर्तन्ते तैश्च आत्मनः परिमाणप्रतिषेधः क्रियते अलोहितम् इत्यादिना रूपवत्वप्रतिषेधः क्रियते। अत्रापि तद्वत् अशब्दम् अस्पर्शम् अरूपम् अव्ययम् इत्यादि तथा अरसं नित्यम् अगन्धवच्च इत्यादिना च द्रव्यत्वप्रतिषेधः क्रियते। यतोहि शब्दः स्पर्शः इत्यादयः गुणाः एतादृशगुणाः परमात्मनि गुणाश्च सर्वदा यदि द्रव्यमाश्रित्येव तिष्ठन्ति तर्हि तादृशं गुणराहित्यम् आत्मनः द्रव्यत्वनिषेधे तत्र विनिगमकं भवति। तथा च कीदृशः इति चेत् नित्यम् इति तथा रसं नित्यमगन्धवच्च इति एताश्च श्रुतयः अपि कारिका यः कारिकया अर्थः प्रतिपादितः तस्मिन् प्रमाणीभूताः भवन्ति। इत्याद्याश्च सर्वानर्थशून्यं परमात्मस्वरूपं प्रतिपादयन्ति। श्रोतस्यापि अर्थस्य न्यायेन निर्णयाय हेतुमाह ज्योतिराकारकत्वादिति स्वप्रकाशज्ञानरूपत्वेन अप्रमेयत्वात् प्रमेयत्वे घटादिवत् जडत्वापत्तेः एतत् अप्रमयं ध्रुवम् इत्यादि श्रुतेश्च इति यद्वर्तते तद्वयम् अग्रिमकक्षायां पश्यामः। अन्यथा अग्रिमकक्षायां पाठनाय कोऽपि विषयः न भविष्यति। तर्हि एतावत्पर्यन्तं यत् पाठितं तावत् पर्याप्तम्। एतावता पाठिते अंशे यदि केऽपि प्रश्नाः